श्री श्यामला शोडशनामस्तोत्रा श्री हयग्रिव उवाचा ताम तस्टुवुहु शोडशः भिर्नाम भिर्ना कवासिनहा तानी शोडशनामानी श्रुनु कुम्भ समुद्भवा संगीत योगिनी श्यामा श्यामला मन्त्रनायिका मन्त्रिणी सचिवेशी च प्रधानेशी शुकप्रिया वीणावती वैणिके च प्रियकप्रिया, नीपप्रिया कदम्बेशी कदम्बवनवासिनी सदा मदा च नामानि षोडशैतानि कुम्भजा एतैर्यः सचिवेशानिं सकृत् स्तौति शरीरवान् तस्य त्रैलोक्यम् अखिलं हस्ते संशयम् इति श्रीब्रह्माण्डपुराणे ललितोपख्याने श्री षोडशनामस्तोत्र सम्पूर्णम्